अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिं जनार्दन वासुदेवा विश्वेश विश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराट् नारायणच्युत नमो नमस्ते देवासमस्ता खलु योगिमुख्याः गन्धर्वविद्याधर यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणौ गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हं त्वा विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामासतं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनी साधु साध्वी ततं प्रोचुः देवाऋषिगणैः सह देवावुचुः राघवेण कृतस्तोत्रम् पञ्चामृतमनुत्तमौ पठन्ति एद्विजवराः तेषां स्वर्गस्तु शाश्वतः अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौ शीत्कमलापतिं गोविन्दकेशभजनार्दन वासुदेवा विश्वेश विश्वमधुसूदनविश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराट् नारायणच्युत नृसिंह नमो नमस्ते దేవా సమస్త ఖలు యోగి ముఖ్యా గంధర్వ విద్యాధరకిన్నరాశాూలం సతం నమతి తం నారసింహంశతోస్ వేదా సమస్త ఖలు శాస్త్రగర్భ विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवाय्वाग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हं विभुरप्रेमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामासतं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वि प्रोचुः देवा ऋषिगणैः चुः राघवेण कृतस्तोत्रौ पञ्चामृतमनुत्तमौ पठन्ति द्विजवराः तेषां स्वर्गस्तु शाश्वतः अहो <laughs> बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौ शीत्कमलापतिं जनार्दन वासुदेवा विश्वेश विश्वमधुसूदनविश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराट् क नारायणच्युतनृसिंह नमो नमस्ते देवा समस्ता खलु योगि गन्धर्व गन्धर्वविद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणौ वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवाय अग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हं विभुरप्रेमेयः त्राता त्वमेकः त्रिविधो विभिन्नः त्वं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामासतं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनी साधु साध्वि ततं प्रोचुः देवा ऋषिगणैः सह देवा ऊचुः राघवेण कृतस्तोत्रौ पञ्चामृतमनुत्तमौ पठन्ति द्विजवराः तेषां स्वर्गस्तु शाश्वतः अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौ शीत्कमलापतिं गोविन्दकेशभजनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराट् नारायणच्युत नृसिंह नमो नमस्ते देवासमस्ता खलु योगिमुख्याः यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणौ गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवाय् त्वमेव तं त्वां सततं नतोस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा चहं त्वा विभुरप्रेमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामासतं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वि ततं प्रोचुः देवा ऋषिगणैः सह राघवेण कृतस्तोत्रम् पञ्चामृतमनुत्तमौ पठन्ति एद् विजयराः तेषां स्वर्गस्तु शाश्वतः अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौ शीत्कमलापतिं गोविन्दकेशभजनार्दन वासुदेवा विश्वेश विश्वमधुसूदनविश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराट् नारायणच्युत नृसिंह नमो नमस्ते దేవా సమస్తా ఖలు యోగి ముఖ్యా గంధర్వ విద్యాధరకిన్నరాశాూలం సతం నమతి తం గతోస్మి వేదాన్ సమస్తాన్ ఖలు శాస్త్రగర్భా विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च विभुरप्रेमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामासतं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वि ततं प्रोचुः देवा ऋषिगणैः सह देवा ऊचुः राघवेण कृतस्तोत्रौ पञ्चामृतमनुत्तमौ पठन्ति द्विजवराः तेषां स्वर्गस्तु शाश्वतः अहो <laughs> बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौ शीत्कमलापतिं गोविन्दकेशभजनार्दन वासुदेवा विश्वेश श्रीपद्मनाभपुरुषोत्तमपुष्कराट नारायणच्युतनृसिंह नमो नमस्ते देवाः समस्ता खलु योगिमुख्याः गन्धर्वविद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणौ गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवाय मरुत त्वमेव तं त्वां सततं नतोऽस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हं ता विभुरप्रेमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामासतं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनी साधु साध्वि ततं प्रोचुः देवा ऋषिगणैः सह देवा ऊचुः राघवेण कृतस्तोत्रौ पञ्चामृतमनुत्तमं पठन्ति एद्विजवराः तेषां स्वर्गस्तु शाश्वतः अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौ शीत्कमलापतिं गोविन्दकेशभजनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराट् नारायणच्युत नृसिंह नमो नमस्ते देवासमस्ता खलु योगिमुख्याः यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणौ गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च त्वा विभुरप्रेमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामासतं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनी साधु साध्वि तं प्रोचुः देवाऋषिगणैः सह देवा राघवेण कृतस्तोत्रम् पञ्चामृतमनुत्तमं पठन्ति द्विजवराः तेषां स्वर्गस्तु शाश्वतः इति श्रीरामविरचितं श्रीनृसिंह पञ्चामृतस्तोत्रं सम्पूर्णम्